विशाल नीलोत्पललोचनायै विकासिपङ्के रुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवायै च नमः शिवाय। शिवशक्ति समन्वितां भारतीय संस्कृतिं हृदि धारयन्तः अयि प्रियाः वार्तावली दर्शकाः, अहमेष नारायण दत्तः नमामि सर्वान्। शिवशक्ति समन्वितासु सनातन परंपरासु नित्यं श्रद्धां वहन्तः अयि प्रिय दर्शकाः, एषा अहं निधिः अपि प्रणमामि संस्कृत प्रियान्। दर्शकाः, अस्माकं वार्तावल्याः विशेषाङ्कः अद्य नूनं शिवशक्तिमयः भवद्भिः अनुभूयेत। तावत् सर्वादौ वार्तावल्याः नूतने अङ्के अनुभवामः शिवतत्त्वस्य शक्तितत्त्वस्य च समन्वितं सुप्रभावम्। एवं परस्परापेक्षा शक्ति शक्तिमतो स्थिता, न शिवेन विना शक्तिर्न शक्त्या विना शिवः। शक्ति और सामर्थ्य एक दूसरे के पूरक होते हैं। केवल क्षमता होना पर्याप्त नहीं, उसे कार्य रूप देने वाली शक्ति भी आवश्यक है। और शक्ति भी तभी सार्थक होती है जब उसके पीछे समर्थ आधार हो। जैसे शिव और शक्ति का अस्तित्व परस्पर अविभाज्य माना गया है, वैसे ही सामर्थ्य और ऊर्जा के समन्वय से ही सृष्टि, प्रगति और सफलता संभव होती हैं। Power and capability complement each other. Only potential is not enough. It needs the strength to put it into action. Likewise, power becomes meaningful only when it is supported by capability. Just as Shiva and Shakti are considered inseparable, creation, progress and success become possible only through the harmony of strength and ability. शोभनम्। शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुं, न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतएव क्रियाशीलाः भूत्वा वयमपि संसारस्पन्दनमात्रं साप्ताहिकं यथा संक्षेपं प्रवाही वार्ताभिः प्रस्तुमः। प्रधानमंत्री नरेंद्र मोदी आभासीय माध्यमेन 19 वृत्त्यवसर प्रख्यापके मेलके विभिन्नानां प्रशासकीय विभागानां 51,000-अधिकेभ्यः नवनियुक्तेभ्यः युवभ्यः नियुक्तिपत्राणि वितीर्णवान्। अत्र अवसरे प्रधानमंत्री युवजनान् अपि संबोधितवान्। प्रधानमंत्री नरेंद्र मोदी पंचदेशानाम् ऐतिहासिक यात्रां सम्पाद्य स्वदेशं प्रत्यावर्तितवान्। संयुक्त अरब अमीराततः इटली देशं यावत् हस्ताक्षरितैः सहमतिपत्रैः विकासाय सम्मिलेत् नवीना गतिः। पंचदेशानाम् ऐतिहासिक यात्राक्रमे प्रधानमन्त्रिणे विभिन्न देशेभ्यः आप्तानाम् अन्ताराष्ट्रिय सम्मानानां संख्या संवर्ध्य 32 समभवत्। खाद्य कृषि संघटनस्य सर्वोच्चम् एग्रिकोला मेडल इत्येतत् सम्माननं समेत्य 3 इतोप्यधिकानि अन्ताराष्ट्रिय सम्माननानि एतदवधौ तस्मै प्रदत्तं गतानि। केरलम् इत्याख्ये राज्ये कांग्रेस दलीयः नेता वी.डी. सतीशन् इत्यसौ राज्यस्य नवमुख्यमन्त्रित्वेन पदगोपनीयतायाः शपथवचनं स्वीकृतवान्। षोडशे असम विधानसभायाः अधिवेशने नवनिर्वाचिताः 17 संख्याकाः विधायकाः संस्कृतभाषायां शपथवचनं स्वीकृतवन्तः। राजनीतिकमञ्चे अपि संस्कृतभाषायाः गौरवप्रतिष्ठापने सहायकः भविष्यति एतादृशः पदक्षेपः। केन्द्रीय माध्यमिक शिक्षा मंडलेन 9-10 कक्षाभ्यां भाषानीत्यां महनीयं परिवर्तनं कृत्वा त्रिभाषा सूत्रपरा नीतिः अनिवार्या कृता अस्ति। साम्प्रतम् आगामि नवशैक्षणिक सत्रात् नवम्याः कक्षायाः छात्रेभ्यः 3 भाषाणाम् अध्ययनम् अभवत् अनिवार्यम्। छोले दा या लोबिये दा, पंजाबी छोले दा या पिंडी चने दा। अब छोलिया हो या लोबिया, पंजाबी छोले या पिंडी चने, सब कुछ मजेदार बने। मास्टर जी नमस्ते, 2 ड्रेसेस बनानी है, ठीक है? ऐसा कुछ। लेकिन मास्टर जी
4 दिन में पार्टी है, बन जाएगी ना पक्का? हो जाएगा। कैसे? फैशन चेंजेस हमेशा, उषा हमेशा। जब धरती चीर कर निकलता है लोहे का पत्थर और मिलता है मोंगिया के जोश से, फिर तपता है, पिघलता है और बनता है फौलाद। अब होता है सरिया सारी खूबियों के साथ। मोंगिया स्टील, मजबूत देश का मजबूत सरिया। यार कल सेंसस वाले आए थे, सारा प्रोसेस तो मोबाइल एप्लीकेशन से हो गया ऑनलाइन। डिजिटल था लेकिन थोड़ा टाइम लग गया यार। अच्छा, टाइम लग गया? हाँ यार। लगता है मेरी बारी। हाँ, जा देख ले। वापस आ गया? हाँ, हो गया। इतनी जल्दी? तेरे को बताया था ना, सेल्फ इन्यूमरेशन लिया था। हेलो, अपने स्टेट का सेंसस सेल्फ एनुमरेशन पोर्टल एक्टिव हो गया है। जल्दी से फॉर्म भर ले। जल्दी से भर ले फॉर्म। भूल गया यार। बस तेरी वही पुरानी आदत। आईडी दिखाई, कंफर्म किया और मिनटों में काम हो गया। ये तो मिस कर गया, आप मिस मत कर देना। घर बैठे सेल्फ एन्यूमरेट करें, जनगणना में जुड़े। गोल्डी छोले मसाले, जहाँ जाएं रिश्ते बने। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। दर्शकाः, जागतिक प्रवाहे अनुभवामः वयं यत् शक्तिसम्पन्नः सन् कश्चन अपि सर्वं शिवं नाम कल्याणमेव इच्छति। एतत् कारणं नूनं शक्ति साधना सहकृता शिवभक्तिः एव स्यात्, यतः जीवनं शिवं शुभम् एव शोभते। तर्हि शिवसहकृतम् एव वृत्तविशेषम् अधुना अनुशीलयामः वयम्। भारतीय ज्ञान परंपरायां शिखरद्योतको वर्तते महान् मेरुर्गिरिः, यो हि सृष्टिकेन्द्रम् उच्चतम स्थानं च द्योतयति। भारतभुवः स्वाभिमान प्रतीकभूतं केन न विदितं सोमनाथ ज्योतिर्लिंग मंदिर शिखरम्। सोमनाथ मंदिर शिखरं नित्यं भावयति यद् भारत भावाः परं परं सन्ति संरताः गगन पवनं संस्पृष्टुमिति। उच्चतम विचार प्रतीकत्वेन निबद्धं मुदित मानसेभ्यः एतत् शिखरं यं हि नित्यं नमति सागरः। एतत् शिखरं 55,उत्तरैकशतपाद परिमितमुन्नतम्, किन्तु अस्य यथार्थम् औन्नत्यं तु परिज्ञायते भारत भुवः संकल्पेन गौरवेण सुदृढ़ श्रद्धया च। शिखरे ध्वजदण्डः 27 फीट उन्नतः, अथ शिखरध्वजः रक्तपटमयः वृषभप्रतिमया तत्पुरतश्च त्रिशूलप्रतिमया भावितः मन्दिरं जनान् च मादयति। शिखरशीर्षस्थितः त्रिशूलप्रणवभावितः कलशः प्रायः 10 टन् परिमितभारयुतः शोभते। सद्य एव श्रीसोमनाथामृतमहोत्सवम् अभिलक्ष्य शिखरात् प्रायः 6,700 किलोग्राम भारयुतात् कलशात् 11 तीर्थेभ्यः 1100 लीटर इति परिमिताभिः पुनीताभिरद्भिः सोमनाथ मंदिरस्याभिषेकः सम्पन्नः। खे शिखरे कलश भावनं संस्थाप्य प्रमुदित मनसा प्रधानमंत्री मोदिना भृशम् अभिव्यक्तं यत् सोमनाथ शिखरं समस्त भारतीयानां गौरवभूतम् उन्नतं च तत्त्वम्, यद्धि द्योतयति विनाशकेषु अराजकेषु च अक्षयत्वम् अखण्डत्वम् अजेयत्वं च इति। मंदिरस्य शिखरस्तंभौ जनान् सततं सञ्चेतयतः यद् भारतदृष्टिः आकाशमिव उन्नता सागरमिव च गभीरा वर्तते। मंदिरशिखरे मन्त्रध्वनिभिः पावितपवनैः ध्वजः सततं भारताय विकासयात्राध्वानं प्रकाशयति। एतस्मादेव अस्मद्गीः पतते यद् राष्ट्रगौरवं
सोमनाथमन्दिरशिखरम् इति। सेव्यः सेव्यः सदा देवः शङ्करः सर्वदुःखः। तेजप्रकाशविहितं वार्तावलीवृत्तं डीडी न्यूज़। आध्यात्मिक परंपरायाः तेजस्वी प्रतीकं सोमनाथ मन्दिरस्य दिव्यं शिखरं हि नूनम्। पुनः शिखरासीनम् एतद् मन्दिरं शिवतत्त्वस्य शक्तिसहकृताम् अनिवार्यतां निरूपयति इति दृढं वक्तुं शक्येत। तर्हि अधुना यथाक्रमं साक्षात्कार प्रभागे शक्ति सहकृतं शिवतत्व विशदकम् एव विशेष संवादं प्रदर्शयामः। नमोस्तु दर्शकेभ्यः। वार्तावल्याः तृतीयाप्रभागान्तर्वर्तिनि संवादक्रमे एतस्मिन् पर्याये अस्माभिः सह संवादार्थम् उपस्थितः अस्ति कश्चन विशिष्टः आचार्यः, यः नवदिल्लीस्थिते श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये पौरोहित्य विभागे आचार्यः अध्यक्षः च अस्ति। भारतीय ज्ञान परंपरा संपोषकः असौ आचार्यः अस्ति प्रोफेसर रामराजः उपाध्यायवर्यः। महोदय, सर्वप्रथमम् एतस्मिन् संवादक्रमे भवते हार्दिकं स्वागतं व्याहरामि। नमो नमः। नमो नमः। भवान् जानात्येव यत् देशे श्री सोमनाथ स्वाभिमान पर्व आचर्यमाणम् अस्ति। अनतिचिरमेव सौराष्ट्रे एतदभिलक्ष्य विशिष्टं तत्र आयोजनं जातं। वस्तुतः एतादृशानाम् आयोजनानां किम् उद्देश्यं लक्ष्यं वा भवान् पश्यति? वस्तुतः भगवतः सोमनाथस्य विषयः अस्ति। तर्हि सोमनाथ स्वाभिमान पर्व इत्यवसरे यत्किमपि जातं तत्तु अतीव आवश्यकम् अस्ति, अनिवार्यम् अपि अस्ति इति वक्तुं शक्यते। यतोहि लिख्यते कि सौराष्ट्र देशे विशदेति रम्ये ज्योतिर्मयं चंद्रकलावतंसं भक्ति प्रदानाय कृपावतीर्णं तम सोमनाथं शरणं प्रपद्ये। भगवतः सोमनाथस्य स्वाभिमान पर्व विषये 1,000 वर्षाणि अतीतानि अस्मिन्नेव आधारीकृत्य सोमनाथ यात्रा इति विषये कथम आक्रमणम् अभवत् तथा च अस्माकं भारतीय संस्कृति कथम तस्योपरि निर्धारिता अस्ति। यतोहि भारतीय संस्कृति दैवी संस्कृति अस्ति। सर्वत्र देवानां महत्वम् अस्ति तथा च स्थापनम् अपि अस्ति। 12 ज्योतिर्लिंगेषु प्रथमं ज्योतिर्लिंगम् अस्ति श्री सोमनाथ ज्योतिर्लिंगम्। तर्हि प्रथमे ज्योतिर्लिंगे यत् कुचक्रपूर्वकम् आक्रमणं जातं तस्य आक्रमणस्य उद्देश्यं केवलं सोमनाथ लिंगस्योपरि आक्रमणं न आसीत्, अस्माकं भारतीय संस्कृति उपरि आक्रमणम् आसीत्। अस्मिन् पर्वणि न केवलं सोमनाथे अपितु सर्वत्र देशे संस्कृत विभागे उतवा संस्कृत विश्वविद्यालये उतवा अन्यत्र सर्वत्र यत्र कुत्रापि संस्कृति सभ्यता विषये चिन्तनम् अस्ति तत्र सर्वत्र सोमनाथ विषये जनाः विशिष्टम् आयोजनं कुर्वन्ति। सर्वे जनाः प्रायः अवगच्छन्ति यत् अभिषेक प्रियो हरः। तर्हि अमृताभिषेकः सञ्जातः। भगवतः श्री सोमनाथस्य यत्किमपि अर्चनस्य विशिष्टं प्रकारम् अस्ति तत् प्रकारम् अस्ति अभिषेकम्। तर्हि अमृताभिषेकः प्रधानमन्त्रिणा यत् जातं तर्हि अस्मिन् स्वाभिमान पर्वणि यत् आयोजनम् अस्ति सर्वकारेण तद् आयोजनं समेषां कृते देशवासीनां कृते परोपकार उपकारकम् अस्ति। 12 ज्योतिर्लिंगेषु अन्यतमं प्रथमं च अस्ति श्री सोमनाथ मन्दिरं। वस्तुतः एतस्य श्री सोमनाथ मन्दिरस्य
वेद पुराणादि शास्त्र गतम किम महात्म्यम अस्ति? सर्वादौ सृष्टि पूर्वम लिंगस्य उद्भवः जातः। ये तो ही द्वादश तत्वानि मुख्य रूपेण ब्रह्मांडे व्याप्तानि सन्ति। तेषु पंचतत्वानि अग्नि पृथ्वी वायु जल क्षिति जल पावक गगन समीरा अहंकार चतुष्टय मन बुद्धि चित्त अहंकार तथा च प्रकृति पुरुष जीवश्च इमानि द्वादश तत्वानि सन्ति। तर्हि एतेषां द्वादश तत्वानाम् अभावे पृथिव्योपरि सृष्टेः परिकल्पना एव नास्ति। अतः सृष्ट्यादौ लिंगानाम् उद्भवः संजातः। तर्हि तस्मात् ज्योतिः प्रकाशः इत्यागच्छत्। तेन प्रकाशेण जनाः प्रकाशिताः अभवन्। अस्मिन् ब्रह्मांडे प्रकाशस्य आविर्भावः संजातः। अतः सर्वादौ लिंगस्य महत्वम् अस्ति। ब्रह्म मुरारि सुरार्चित लिंगम। तत्र लिंग अर्चन प्रकरणे लिखितमस्ति कि सर्वेषां देवानां कृते लिंगम अर्चनीयम अस्ति। ज्ञानादि विषय अपि कथं ज्ञानार्जनं भविष्यति, अंधकारात् कथं वयं बहिः गच्छामः, प्रकाशस्य अनुभवं करिष्यामः। एतादृशस्य सर्वस्य ज्ञानं यत् भवति तस्मिन् ज्ञाने मूलभूतं कारणं लिंगम् अस्ति। तर्हि लिंगस्य महत्वं पौरोहित्य शास्त्रे अथवा वेदे पुराणे सर्वत्र नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः इत्यनेन प्रकारेण यत् मंत्रे प्रतिपादितमस्ति तत् शिवस्य स्वरूपं लिंगस्य एव स्वरूपं प्रतिपादितमस्ति वेदे। अतः मंत्रेषु पुराणेषु यत्र कुत्रापि दृश्यते तत्र सर्वत्र लिंगस्य भगवतः सोमनाथस्य उतवा द्वादश ज्योतिर्लिंगस्य उतवा दिव्यलिंगस्य उतवा सहस्राणां लिंगानां तत्र वर्णनं प्राप्यते। विशिष्ट रूपेण चंद्रकलावतंसं चंद्रस्य यत् स्वरूपम् अस्ति तस्य स्वरूपं संपूर्णे विश्वे अस्ति। ततः संपूर्णे विश्वे कल्याणात्मिका यद् दृष्टि कुत्रापि प्राप्यते तद्दृष्टि सोमनाथे अस्ति। एवम् एतस्मिन्नेव क्रमे ज्ञातुमिच्छामः यत् शिवतत्त्वं भारतीयसंस्कृतेः अङ्गभूतमस्ति। एतस्मिन् विषये कथं भवादृशाः आचार्याः प्रतिपादयन्ति? भगवतः शिवस्य स्वरूपं किमस्ति? अर्धनारीश्वर स्वरूपम् अस्ति। अन्यः कोऽपि नास्ति। ईश्वरः अपि अस्ति, नारी अपि अस्ति। शक्ति स्वरूपः अस्ति, पुरुष स्वरूपः अस्ति। पुरुष स्वरूपः अस्ति, प्रकृति स्वरूपम् अस्ति। तर्हि प्रकृति पुरुषात्मकं जगत् अग्निसोमात्मकं जगत् यत्र वेदे प्राप्यते तर्हि अत्र प्रकृति पुरुषात्मकं जगत् इति अस्ति। इत्यस्मिन् विषये भगवतः शिवस्य एव स्वरूपम् आगच्छति। अतः शिवस्वरूपे शिवत्वं विद्यते, कल्याणत्वं विद्यते। यतोहि सर्वे जनाः कल्याणस्य इच्छां कुर्वन्ति। कल्याणमस्ति श्रेयस्करं, तत्र समेषां कल्याणं भवति। तस्य रूपस्य अर्चनं वन्दनं चिन्तनम् अध्ययनं मननं निधिध्यासनं यत्किमपि क्रियते तत् सर्वं कल्याणात्मकं भवति। वस्तुतः यत्किमपि भगवतः अर्चनं वन्दनम् अस्ति तत् न केवलम् आध्यात्मिकम् अपितु पूर्णरीत्या वैज्ञानिकम् अपि अस्ति। यतोहि यत्किमपि तत्र समर्पणं क्रियते, यथा शिवस्य मूर्ति अस्ति अथवा कस्यापि देवस्य मूर्ति अस्ति, तर्हि भारतीय पौरोहित्य परंपरानुसारेण तत्र किं क्रियते? समर्पणं क्रियते। तर्हि तेन किं भवति? प्राप्तिर्भवति। पुण्यदः पुण्यमाप्नोति इति अंगिरायाः वचनमस्ति। पुण्यदः पुण्यमाप्नोति शतशो सहस्रशः। अर्थात यस्य प्रदानं देवानां कृते भवति
तस्य प्राप्तिर्भवति। वर्तमाने आधुनिके जुगे प्रायः जनाः यंत्र प्रक्रियायां रक्ताः भवन्ति, अनुरक्ताः भवन्ति। तर्हि तेन किं भवति? अवसादानाम् आगमनं भवति, दुःखानाम् आगमनं भवति, रोगाणाम् आगमनं भवति। तर्हि दर्शनादिकं क्रियते चेत् अथवा आध्यात्मिक जे विचाराः अस्माकं शास्त्रेषु प्रतिपादिताः सन्ति तेषां परिपाल्यते चेत् तादृशस्य अवसादस्य निवारणाय रक्षा भवति। अस्तु महोदय, एतस्मै शिवतत्त्वख्यापकाय संवादाय भवान् समयं कल्पितवान्। तदर्थं दूरदर्शन समाचार पक्षतः वार्तावलीगण पक्षतः च भवते हार्दिकान् धन्यवादान् व्याहरामि। नमो नमः। नमो नमः। चमकी चाट से क्या बना है? आलू चाट या फ्रूट चाट, स्वाद बढ़ाए चमकी चाट। स्वादिष्ट पकोड़े और बरसान, अरे चमकी चाट है इसकी जान, चमकी चाट है इसकी जान, हर जुबान पे ये छाया। अब बताओ स्वाद आया? असली स्वाद सिर्फ चमकी चाट। मास्टर जी नमस्ते, 2 ड्रेसेस बनानी है, ठीक है? ऐसा कुछ। लेकिन मास्टर जी 4 दिन में पार्टी है, बन जाएगी ना पक्का? हो जाएगा। कैसे? फैशन चेंजेस हमेशा, उषा हमेशा। मिलके कदम बढ़ाए, न्याय की राह अपनाए, ना खर्च ना देरी, लोक अदालत देगी राहत गहरी, एक ही दिन में मामला हल करवाए, कोर्ट की भाग दौड़ से बचाए। सुलभ समाधान, सहज प्रक्रिया, घर वापस सुख से जाएं। न्याय में न हो कोई बाधा, 1510 पर सहायता पाएं। लोक अदालत, त्वरित, निष्पक्ष और सुलभ न्याय। कम ब्याज पे लोन चाहिए, वो भी ऐप से। वाह! फंसा! अनजान ऐप से बचें। RBI कहता है जानकार बनिए, सतर्क रहिए। गोल्डी छोले मसाले, जहाँ जाएं रिश्ते बनाएं। गोल्डी लाए हैं फ्रेश लॉक टेक्नोलॉजी, जो रखे मसालों को हर समय फ्रेश। अधुना शिवभक्ति रसपूरितां स्तुतिम् एव श्रोतुं मनो मे कामयते। मन्ये शिवभक्तिं शिवशक्तिं च शृण्वन्तः अधुना दर्शकाः अपि अस्मदीयाः संस्कृत संगीत निर्झरी क्रमे तत्सम्बद्धामेव स्तुतिं श्रोतुकामाः भवेयुः। तर्हि अविलम्बं शृणुमः शिवभक्ति सहकृतं स्तुतिविशेषम् एतम् अधुना। सुवर्णपद्मिनी तटान्ते दिव्यहर्म्यवासिने, सुपर्णवाहन प्रियाय सूर्यकोटितेजसे, अपर्णया विहारिणे फणाधरेन्द्रधारिणे, सदा नमः शिवाय ते सदा शिवाय शम्भवे। सतुङ्गभङ्गजह्नुजा सुधांशुखण्डमौलये, पतंग पंकजा सुहृद कृपीट योनि चक्षुषे, भुजंगराज मंडनाय पुण्यशाली बंधवे, सदा नमः शिवाय ते सदा शिवाय शंभवे। चतुर्मुखाननारविन्द वेद गीत भूतये, चतुर्भुजानुजा शरीर शोभमान मूर्तये, चतुर्विधार्थ दान शौंड तांडव स्वरूपिणे, सदा नमः शिवाय ते सदा शिवाय शंभवे। प्रिय दर्शकाः, शिवः शान्तिः शक्तिः च प्रेरणा इति वक्तुं शक्यते। उभयोः समन्वयेन एव संस्कृतिः जीवति, ततः सञ्जीवयति च सर्वान्। अतः अस्माभिः सर्वैः संस्कृतिरक्षणाय परम्परापोषणाय च निरन्तरं यत्नः करणीयः। तावत् अधुना अर्धहोरावधिकस्य एतस्य अङ्कस्य समापनम् उद्घोषयामः। सहैव भवदीय प्रतिस्पन्दनादिकमपि सततं प्रतीक्षमाणाः वयं पुनरागन्तुम् अनुज्ञां वाञ्छामः।
तर्हि पुनर्मिलामः अभिनवे अङ्के स्वीकुर्वन्तु पुनर्नमः। मधुरिपुविधिशक्रमुख्यदेवैरपि नियमार्चितपादपङ्कजाय कनकगिरीशरासनाय तुभ्यं रजतसभापतये नमः शिवाय। हालास्यनाथाय महेश्वराय हालाहलालङ्कृतकन्